साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अग्रिम प्रसंगे हरिहरेशः नाम्ना एक राजा आसीत्। सः एक भव्य मन्दिरं निर्मितुम् ऐच्छत्, परन्तु सः श्रीकृष्णस्य मूर्तिं प्राप्तुं संशयालुः आसीत्। पश्यामः किम् अभवत्। किमर्थं चिन्ताक्रान्तः राजन्? मन्त्रीवर्य, अस्माकं मन्दिरे एकां मनोहारी कृष्णस्य मूर्ति इच्छामि। एतत् कथं करणीयम् इति चिन्ता मम निद्रां हरति सम्प्रति। चिन्तां त्यजतु राजन्। अधुना अस्माकं राज्ये एकः साधुपुरुषः आगतः। स एव भवतः चिन्तायाः सम्यक् निराकरणं कर्तुं शक्नोति। एवं तर्हि सत्वरं गच्छामः तं मिलितुम् इदानीमेव। आज्ञाम्। आयुष्मान भव। मुनिवर, अस्माकं राजा काचित् चिन्ता भवति। प्रणाम मुनिवर। आयुष्मान भव। मुनिवर, अस्माकं मन्दिरे एकं मनोहारी कृष्णस्य मूर्तिम् इच्छामि। एतत् कथं करणीयम् इति चिन्ता मम निद्रां हरति सम्प्रति। सा चिन्ता मम मनसि महाराज। कार्यार्थं मम आशीषाः सन्ति राजन्। चिन्तां त्यजतु। एवं करोतु। मूर्तिनिर्माणस्य कृते यस्याः शीलायाः अन्वेषणं भवेत्, चयनं च भवेत्, सा शीला मां दर्शयतु। तां दृष्ट्वा कार्यार्थं सा समीचीना भविष्यति अथवा न, तद् वदिष्यामि। एवं करोतु राजन्। तेन कार्ये विघ्नाः अपि न भविष्यन्ति। एवमेव करोतु। कल्याणमस्तु। राजा शिल्पकारम् आहूय स्वामिनः उपदेशं निर्दिष्टवान्। क्षम्यतां मन्त्रीवर, क्षम्यतां महाराज, परन्तु साधु महोदयः किमर्थं शीलां द्रष्टुम् इच्छति? तस्य किमपि आवश्यकता नास्ति। अहं बाल्यात् अद्य पर्यन्तं 24 वर्षेभ्यः मूर्तिकारः अस्मि। अद्य पर्यन्तम् अहं बहु अतिसुन्दराः मूर्तयः निर्मितवान्। एतस्याः मूर्तेः अपि निर्मितुं समर्थः अस्मि। एतस्मिन् विश्वे अहं सर्वोत्तमः शिल्पकारः अस्मि इति जनाः वदन्ति। आज्ञां ददातु। अहम् एकमासान्तरे भवतः कृते एकां सुन्दरां श्रीकृष्णमूर्तिम् आनयिष्यामि। तावत् अस्तु। सत्वरं कार्यारम्भं करोतु। परन्तु महाराज, मूर्ति मनोरम्या भवेत्। अवश्य महाराज। शिल्पकारः स्वामिनः उपदेशं न अङ्गीकृत्य मूर्तेः निर्माणम् आरब्धवान्।
एकेका मूर्ति खंडिता जाता, कदाचित् हस्तः, कदाचित् पादः, कदाचित् नासिका। सः दुःखी अभवत्। सः मूर्तेः निर्माणं पूर्णी कर्तुं न शक्तवान्। अग्रे पश्यामः। भो शिल्पी, का वार्ता? अस्माकं मूर्ति कुत्र अस्ति? महाराज द्रष्टुमिच्छति। क्षम्यतां महाराज, किन्तु किन्तु किम्? किन्तु महाराज, मम जीवने अद्य पर्यन्तम् एतादृशी अवस्था कदापि न आगता। अहं बहु प्रयत्नान् कृतवान्, परन्तु मूर्तिं निर्मितुम् असफलः अस्मि। एतस्याः मूर्तेः कृते अहं 10 शिलाः उपयुज्य प्रयत्नान् कृतवान्, परन्तु सर्वाः भग्नाः जाताः। मम दोषः, क्षम्यतां, बहु लज्जितः अस्मि। महाराज, मम विचारे अस्य साधुपुरुषस्य निर्देशस्य अनङ्गीकरणम् एवम् अस्माकं दोषः। इदानीं तमेव शरणं गच्छेमि। सत्यमेव मन्त्रिवर्य, तर्हि तावत् गच्छामि। भो शिल्पी, भवान् अपि चलतु। प्रणाम मुनिवर। विजयी भव। का वार्ता राजन? भो शिल्पी, प्रणामः मुनिवर। आयुष्मान भव पुत्र। मुनिवर, महाराजः मह्यं मूर्तिनिर्माणस्य कार्यं दत्तवान्, परन्तु अहङ्कारवशात् अहं भवतः निर्देशं न श्रुतवान्। इति कारणेन मूर्तिं निर्मितुम् असफलः अस्मि। मम दोषः, क्षम्यताम्। अद्य किं करणीयं न जानामि। कृपया मार्गं दर्शयतु। ईश्वरस्य सृष्टिः सः एव जानाति वत्स। कस्मिन् किं निवसति सः एव जानाति। भवतु, इदानीं चिन्तां त्यज। एवं कुरु। अद्य पर्यन्तं मूर्तिनिर्माणस्य कृते यत् स्थाने शीलान्वेषणं जातं तत् स्थानं तु न योग्यम्। इदानीं राज्यस्य उत्तरदिशं गत्वा तत्र शीलान्वेषणं कुरु। एकां योग्यां शीलां चित्वा मां दर्शयतु। तां दृष्ट्वा एव निर्णयं करिष्यामि। कल्याणम्। आज्ञा स्वामिन्। शिल्पकारः शीघ्रमेव स्वामिनः निर्दिष्टे स्थले एकः शिलाखण्डः प्राप्तवान्। शिल्पकारः मुनेः आशीर्वादं प्राप्य मूर्तेः निर्माणम् आरब्धवान्। सा एकां सुन्दरीं मूर्तिं निर्मितवान्। शिल्पकारः राजा
च मन्त्रिः स्वामिनः आश्रमं गतवान्। पश्यामः। प्रणामः मुनिवर। कल्याणमस्तु राजन्। आगमनस्य किं प्रयोजनं? सर्वं सम्यक् वा? आं मुनिवर। मुनिवर, भवतः आशीर्वादेन एक अतीव रम्यः विग्रहः सज्ज इदानीं। तर्हि मन्दिरे तस्य प्रतिष्ठापनं भवतः दिव्याम् उपस्थित्यां भवेत्, एषा मम प्रार्थना। तथास्तु राजन्। प्रणामः मुनिवर। आयुष्मान् भव पुत्र। मुनिवर, भवतः समीचीनां सूचनाम् अहं श्रुतवान्। अपि च एका विशालां सुन्दरीं श्रीकृष्णमूर्तिं निर्मितुं सफलता प्राप्तवान्। मम तु केवलं कला, परन्तु भवतः तु साक्षात् ईश्वरीयं ज्ञानं। भवान् तु मम कृते साक्षात् ईश्वरः। सत्यमेव महाराज, भवान् तु साक्षात् अवतार पुरुषः एव। अहम् अवतार पुरुषः नास्मि मन्त्रिवर। अहं तु भवत्सदृशः एव। भवतां सर्वेषां समस्या निवारणार्थम् अहं मम आध्यात्मिकज्ञानम् उपयुक्तवान्। आध्यात्मिकज्ञानं सर्वं द्रष्टुं शक्नोति। तेन न दृष्टं तत्तु अखिलब्रह्माण्डे किमपि न। प्रापञ्चिका, व्यावहारिका, शारीरिका, मानसिका, वैज्ञानिका वा कस्याः समस्यायाः परिपूर्णः कः उपायः इति आध्यात्मिकज्ञानेन एव ज्ञायते। यथार्थम् आध्यात्मिकज्ञानं तु साक्षात् ईश्वरशक्तितुल्यं भवति। ज्योतिरूपम् अरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वस्रूपस्थं सर्वेशं सर्वतोमुखं योगिशं योगविनिष्णातं योगिनं योगनिरूपणं वन्दे ज्ञानदं कूटस्थम् अचलं ज्ञानं परमं ब्रह्म ज्ञानं परमं ब्रह्म। ज्ञानं परमं प्रभुं सर्वेषां मनसि भवेत् इति प्रार्थना।